ॐ नमो भगवते रुद्राय। अथ श्रीमाहेश्वरकवचं राजोवाच। अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभागा विस्तरेण ममाग्रतः। भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पोतात्मा सम्भवेन्नरः। कृत्वा न्यासमिमं यस्तो सङ्ग्रामप्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः। प्रभवन्ति रिपुः क्वापि भवेच्छिवपराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम्। एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूतान् पिशाचाश्च कूष्माण्डान् विनायकाः। शिवस्मरणमात्रेण न विशन्ति कलेवरे त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना। ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः। वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः। वामदेव ऊर्ध्वरतो रक्षेद्धो रक्षेत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः। विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतो। भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः। उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायां मन्धकध्वंसी दन्तान् रक्षतु मृत्युजित्। नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः। त्रिपुरारिः स्कन्धदेशे बाहुवोश्च चन्द्रशेखरः। हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत्। भवानीशः पातु हृदयं पातु उदरकटिर्मृडः। गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः। जङ्घोरौ चरणे भीमः सर्वाङ्गे केशवप्रियः। रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत्। रक्तमज्जावसामासा शुक्रे वसुगुणार्चितः। प्राणापानसमानेषु दानव्यानेषु धूर्जटिः। रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः। कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं। ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य सम्मार्ज्य क्षिपेद्दीपशिखे ज्वरम्। एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम्। अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं। भूताभिषङ्गसगर्तं च भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर। जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर
कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माशमरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रुद्रा कोष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरं सख्यव्रतस्य दानस्य यज्ञस्यास्तीव शास्त्रतः न संख्या विद्यते शम्भो सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनोत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रज्ञाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावकोप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेच्चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरं राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः कृत्वा न्यासमिमं यस्तो सङ्ग्रामप्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः कापि भवेच्छिवपराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूतान् पिशाचाश्च कूष्माण्डान् विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वरतो रक्षेद्धो रक्षेत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतो भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायां मन्धकध्वंसी दन्तान् रक्षतु मृत्युजित् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाहुवोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः
गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरो चरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत् रक्तमज्जावसामासा शुक्रे वसुगुणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटेः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य क्षिपेद्दीपशिखे ज्वरम् एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिषङ्गसगर्तं च भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माशमरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रुद्र कोष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरं सख्यव्रतस्य दानस्य यज्ञस्यास्तेव शास्त्रतः न संख्या विद्यते शम्भो सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनोत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रज्ञाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावकोप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेत् चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरं राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः भृगुर्वाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः कृत्वा न्यासमिमं यस्तो सङ्ग्रामप्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः कापि भवेच्छिवपराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूतान् पिशाचाश्च कूष्माण्डान् विनायकाः शिवस्मरणमात्रेण
न विशन्ति कलेवरे त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वरतो रक्षेद्धो रक्षेत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतो भ्रुवोर्मध्ये महातेजास् त्रिनेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायां मन्धकध्वंसी दन्तान् रक्षतु मृत्युजित् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाहुवोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरो चरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत् रक्तमज्जावसामासा शुक्रे वसुगुणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटिः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य सम्मार्ज्य शिपेद्दीपशिखे ज्वरम् एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिषङ्गसगर्तं च भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माशमरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रुद्र कोष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरं सख्यव्रतस्य दानस्य यज्ञस्यास्तीव शास्त्रतः न संख्या विद्यते शम्भो सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनोत्तमं
न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रज्ञाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावकोप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेत् चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरं राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः कृत्वा न्यासमिमं यस्तो सङ्ग्रामप्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः क्वापि भवेच्छिवपराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वरतो रक्षेद्धो रक्षेत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतो भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायां मन्धकध्वंसी दन्तान् रक्षतु मृत्युजित् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाहुवोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरो चरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत् रक्तमज्जावसामासा शुक्रे वसुगुणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटिः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य सम्मार्ज्य क्षिपेद्दीपशिखे ज्वरम् एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यदुःखदुराधर्षं
कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिसङ्गसगर्तं च भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माशमरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रुद्र कोष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरं सख्यव्रतस्य दानस्य यज्ञस्यास्तेव शास्त्रतः न संख्या विद्यते शम्भो सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनोत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रज्ञाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावकोप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेत् चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरं राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः कृत्वा न्यासमिमं यस्तो सङ्ग्रामप्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः कापि भवेच्छिवपराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूतान् पिशाचाश्च कूष्माण्डान् विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वरतो रक्षेद्धो रक्षेत्रिलोचनः पुरारिः पुरतः पातु कपर्दे पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतो भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायां मन्धकध्वंसे
दन्तान् रक्षतु मृत्युजित् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाहुवोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरो चरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत् रक्तमज्जावसामासा शुक्रे वसुगुणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटिः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य क्षिपेद्दीपशिखे ज्वरम् एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिषङ्गसगर्तं च भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माशमरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रुद्रा कोष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरं सख्यव्रतस्य दानस्य यज्ञस्यास्तीव शास्त्रतः न संख्या विद्यते शम्भो सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनोत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रज्ञाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावकोप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेच्चेन्नरो नित्यं सव्रजेच्छाङ्करं पुरं राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः कृत्वा न्यासमिमं यस्तो सङ्ग्रामप्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः
प्रभवन्ति रिपुः कापि भवेत् शिवपराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूतान् पिशाचाश्च कूष्माण्डान् विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वरतो रक्षेद्धो रक्षेत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतो भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायां मन्धकध्वंसी दन्तान् रक्षतु मृत्युजित् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाहुवोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरो चरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत् रक्तमज्जावसामासा शुक्रे वसुगुणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटिः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य शिपेद्दीपशिखे ज्वरम् एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिषङ्गसगर्तं च भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माशमरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रुद्रा कोष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो
वसेच्छिवपुरे चिरं सख्यव्रतस्य दानस्य यज्ञस्यास्तीव शास्त्रतः न संख्या विद्यते शम्भो सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनोत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रज्ञाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावकोप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेत् चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरं राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पोतात्मा सम्भवेन्नरः कृत्वा न्यासमिमं यस्तो सङ्ग्रामप्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः कापि भवेच्छिवपराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूतान् पिशाचाश्च कूष्माण्डान् विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वरतो रक्षेद्धो रक्षेत्रिलोचनः पुरारिः पुरतः पातु कपर्दे पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतो भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायां मन्धकध्वंसी दन्तान् रक्षतु मृत्युजित् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाहुवोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरो चरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत् रक्तमज्जावसामासा शुक्रे वसुगुणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटिः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं
ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य सम्मार्ज्य क्षिपेद्दीपशिखे ज्वरम् एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिषङ्गसगर्तं च भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माशमरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रुद्र कोष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरं सख्यव्रतस्य दानस्य यज्ञस्यास्तीव शास्त्रतः न संख्या विद्यते शम्भो सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनोत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रज्ञाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावकोप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेत् चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरं श्रीमाहेश्वरकवचं श्रीमहेश्वरार्पणमस्तु। नारदाय सनत्कुमार प्रोक्तम् अथ श्रीमाहेश्वरस्तोत्रम् सनत्कुमार उवाच शृणु नारद वक्ष्यामि दिव्यं माहेश्वरं स्तवं यस्य पाठेन पूजायां सिद्ध्यन्ति मनवोऽखिलाः धराम्बोऽग्निमरुद्योमा मखीशेन्द्वर्कमूर्तये सर्वभूतान्तरस्थाय शङ्कराय नमो नमः श्रुत्यन्तकृतवासाय श्रुतये श्रुतिजन्मने अतीन्द्रियाय महसे शाश्वताय नमो नमः स्थूलसूक्ष्मविभागाभ्यामनिर्देश्याय शम्भवे भवाय भवसम्भूता दुःखहन्त्रे नमो नमः तर्कमार्गातिदूराय तपसां फलदायिने चतुर्वर्गवदान्याय सर्वज्ञाय नमो नमः आदिमध्यान्तशून्याय निरस्ताशेषभीतये योगिधेयाय महते निर्गुणाय नमो नमः विश्वात्मने विविक्ताय विलसच्चन्द्रमौलये कन्दर्पदर्पनाशाय कालहन्त्रे नमो नमः विशासनाय विहरत् धृषस्कन्धमुपेयुषे सरिद्दामसमाबद्ध कपर्दाय नमो नमः शुद्धाय शुद्धभावाय शुद्धानामन्तरात्मने पुरान्तकाय पूर्णाय पुण्यनाम्ने नमो नमः भक्ताय निजभक्तानां भुक्तिमुक्तिप्रदायिने
विवाससे निवासाय विश्वेशां पतये नमः त्रिमूर्तिमूलभूताय त्रिनेत्राय त्रिशूलिने त्रिधाम्ने धामरूपाय जन्मदाय नमो नमः देवासुरशिरोरत्न किरीटारुणिताङ्घ्रये कान्ताय निजकान्तायै दत्तार्धाय नमो नमः एतद् स्तोत्रं महेशस्य प्रोक्तं सर्वाघनाशनं शिवसान्निध्यदं विप्र सर्पतन्त्रप्रकाशकम् एतत्ते सुमहत्तन्त्रे सर्वदेवप्रकाशकं लोकाभिलाषसम्पूर्ते क्रियासाधनसङ्गतं सनत्कुमार उवाच शृणु नारद वक्ष्यामि दिव्यं माहेश्वरं स्तवं यस्य पाठेन पूजायां सिद्ध्यन्ति मनवोऽखिलाः धराम्बोऽग्निमरुद्योमा मखेशेन्द्वर्कमूर्तये सर्वभूतान्तरस्थाय शङ्कराय नमो नमः श्रुत्यन्तकृतवासाय श्रुतये श्रुतिजन्मने अतीन्द्रियाय महसे शाश्वताय नमो नमः स्थूलसूक्ष्मविभागाभ्यामनिर्देश्याय शम्भवे भवाय भवसम्भूता दुःखहन्त्रे नमो नमः तर्कमार्गातिदूराय तपसां फलदायिने चतुर्वर्गवदान्याय सर्वज्ञाय नमो नमः आदिमध्यान्तशून्याय निरस्ताशेषभीतये योगिधेयाय महते निर्गुणाय नमो नमः विश्वात्मने विविक्ताय विलसच्चन्द्रमौलये कन्दर्पदर्पनाशाय कालहन्त्रे नमो नमः विशासनाय विहरत् धृषस्कन्धमुपेयुषे सरिद्धामसमाबद्ध कपर्दाय नमो नमः शुद्धाय शुद्धभावाय शुद्धानामन्तरात्मने पुरान्तकाय पूर्णाय पुण्यनाम्ने नमो नमः भक्ताय निजभक्तानां भुक्तिमुक्तिप्रदायिने विवाससे निवासाय विश्वेशां पतये नमः त्रिमूर्तिमूलभूताय त्रिनेत्राय त्रिशूलिने त्रिधाम्ने धामरूपाय जन्मदाय नमो नमः देवासुरशिरोरत्न किरीटारुणिताङ्घ्रये कान्ताय निजकान्तायै दत्तार्धाय नमो नमः एतद् स्तोत्रं महेशस्य प्रोक्तं सर्वाघनाशनं शिवसान्निध्यदं विप्र सर्पतन्त्रप्रकाशकम् एतत्ते सुमहत्तन्त्रे सर्वदेवप्रकाशकं लोकाभिलाषसम्पूर्ते क्रियासाधनसङ्गतं सनत्कुमार उवाच शृणु नारद वक्ष्यामि दिव्यं माहेश्वरं स्तवं यस्य पाठेन पूजायां सिद्ध्यन्ति मनवोऽखिलाः धराम्बोऽग्निमरुद्योमा मखेशेन्द्वर्कमूर्तये सर्वभूतान्तरस्थाय शङ्कराय नमो नमः श्रुत्यन्तकृतवासाय श्रुतये श्रुतिजन्मने अतीन्द्रियाय महसे शाश्वताय नमो नमः स्थूलसूक्ष्मविभागाभ्यामनिर्देश्याय शम्भवे भवाय भवसम्भूता दुःखहन्त्रे नमो नमः तर्कमार्गातिदूराय तपसां फलदायिने चतुर्वर्गवदान्याय सर्वज्ञाय नमो नमः आदिमध्यान्तशून्याय निरस्ताशेषभीतये योगिधेयाय महते निर्गुणाय नमो नमः विश्वात्मने विविक्ताय विलसच्चन्द्रमौलये
कन्दर्पदर्पनाशाय कालहन्त्रे नमो नमः विशासनाय विहरत् धृषस्कन्धमुपेयुषे सरिद्धामसमाबद्ध कपर्दाय नमो नमः शुद्धाय शुद्धभावाय शुद्धानामन्तरात्मने पुरान्तकाय पूर्णाय पुण्यनाम्ने नमो नमः भक्ताय निजभक्तानां भुक्तिमुक्तिप्रदायिने विवाससे निवासाय विश्वेशां पतये नमः त्रिमूर्तिमूलभूताय त्रिनेत्राय त्रिशूलिने त्रिधाम्ने धामरूपाय जन्मदाय नमो नमः देवासुरशिरोरत्न किरीटारुणिताङ्घ्रये कान्ताय निजकान्तायै दत्तार्धाय नमो नमः एतद् स्तोत्रं महेशस्य प्रोक्तं सर्वाघनाशनं शिवसान्निध्यदं विप्र सर्पतन्त्रप्रकाशकम् एतत्ते सुमहत्तन्त्रे सर्वदेवप्रकाशकं लोकाभिलाषसम्पूर्ते क्रियासाधनसङ्गतं सनत्कुमार उवाच शृणु नारद वक्ष्यामि दिव्यं माहेश्वरं स्तवं यस्य पाठेन पूजायां सिद्ध्यन्ति मनवोऽखिलाः धराम्बोऽग्निमरुद्योमा मखेशेन्द्वर्कमूर्तये सर्वभूतान्तरस्थाय शङ्कराय नमो नमः श्रुत्यन्तकृतवासाय श्रुतये श्रुतिजन्मने अतीन्द्रियाय महसे शाश्वताय नमो नमः स्थूलसूक्ष्मविभागाभ्यामनिर्देश्याय शम्भवे भवाय भवसम्भूता दुःखहन्त्रे नमो नमः तर्कमार्गातिदूराय तपसां फलदायिने चतुर्वर्गवदान्याय सर्वज्ञाय नमो नमः आदिमध्यान्तशून्याय निरस्ताशेषभीतये योगिधेयाय महते निर्गुणाय नमो नमः विश्वात्मने विविक्ताय विलसच्चन्द्रमौलये कन्दर्पदर्पनाशाय कालहन्त्रे नमो नमः विशासनाय विहरत् धृषस्कन्धमुपेयुषे सरिद्धामसमाबद्ध कपर्दाय नमो नमः शुद्धाय शुद्धभावाय शुद्धानामन्तरात्मने पुरान्तकाय पूर्णाय पुण्यनाम्ने नमो नमः भक्ताय निजभक्तानां भुक्तिमुक्तिप्रदायिने विवाससे निवासाय विश्वेशां पतये नमः त्रिमूर्तिमूलभूताय त्रिनेत्राय त्रिशूलिने त्रिधाम्ने धामरूपाय जन्मदाय नमो नमः देवासुरशिरोरत्न किरीटारुणिताङ्घ्रये कान्ताय निजकान्तायै दत्तार्धाय नमो नमः एतद् स्तोत्रं महेशस्य प्रोक्तं सर्वाघनाशनं शिवसान्निध्यदं विप्र सर्पतन्त्रप्रकाशकम् एतत्ते सुमहत्तन्त्रे सर्वदेवप्रकाशकं लोकाभिलाषसम्पूर्ते क्रियासाधनसङ्गतं सनत्कुमार उवाच शृणु नारद वक्ष्यामि दिव्यं माहेश्वरं स्तवं यस्य पाठेन पूजायां सिद्ध्यन्ति मनवोऽखिलाः धराम्बोऽग्निमरुद्योमा मखेशेन्द्वर्कमूर्तये सर्वभूतान्तरस्थाय शङ्कराय नमो नमः श्रुत्यन्तकृतवासाय श्रुतये श्रुतिजन्मने अतीन्द्रियाय महसे शाश्वताय नमो नमः स्थूलसूक्ष्मविभागाभ्यामनिर्देश्याय शम्भवे
भवाय भवसम्भूता दुःखहन्त्रे नमो नमः। तर्कमार्गातिदूराय तपसां फलदायिने चतुर्वर्गवदान्याय सर्वज्ञाय नमो नमः। आदिमध्यान्तशून्याय निरस्ताशेषभीतये योगिधेयाय महते निर्गुणाय नमो नमः। विश्वात्मने विविक्ताय विलसच्चन्द्रमौलये कन्दर्पदर्पनाशाय कालहन्त्रे नमो नमः। विशासनाय विहरत् धृषस्कन्धमुपेयुषे सरिद्धामसमाबद्ध कपर्दाय नमो नमः। शुद्धाय शुद्धभावाय शुद्धानामन्तरात्मने पुरान्तकाय पूर्णाय पुण्यनाम्ने नमो नमः। भक्ताय निजभक्तानां भुक्तिमुक्तिप्रदायिने विवाससे निवासाय विश्वेशां पतये नमः। त्रिमूर्तिमूलभूताय त्रिनेत्राय त्रिशूलिने त्रिधाम्ने धामरूपाय जन्मदाय नमो नमः। देवासुरशिरोरत्न किरीटारुणिताङ्घ्रये कान्ताय निजकान्तायै दत्तार्धाय नमो नमः। एतद् स्तोत्रं महेशस्य प्रोक्तं सर्वाघनाशनं शिवसान्निध्यदं विप्र सर्पतन्त्रप्रकाशकम्। एतत्ते सुमहत्तन्त्रे सर्वदेवप्रकाशकं लोकाभिलाषसम्पूर्ते क्रियासाधनसङ्गतं। श्रीनारदपुराणे पूर्वभागे 79तमाध्यायान्तर्गतं नारदाय सनत्कुमार प्रोक्तं माहेश्वरस्तोत्रम्।